नमो हिरण्यवाहवे सेनान्ये विदान्तवकये नमो नमो यक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः रवीन्द्राय धीमहि पतीनां पतये नमो नमो हरिकेशायो भवेतिने पुष्टानां पतये नमो नमो पौरुषाय व्याधिनेनानां पतये नमो नमो भवसेन्द्रैरानां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः सूर्याय हन्त्यै वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्त्राय खगीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः गणपति सबो नमो नमो वीडियो हमने कंटिन्यू किया सबो नमो नमो निरूपेभ्यो विश्वरूपेभ्य सबो नमो नमः सेनाभ्यः सेनानिभ्यः सबो नमो नमो रघुभ्यो हरतेभ्यः सबो नमो नमः क्षतिभ्यः संग्रहेभ्यः सबो नमो नमो महाभ्यो भवकेभ्यः सबो नमः नमस्कृत्यर्भकारेभ्यः सबो नमो नमः पुराणेभ्यः कर्माणेभ्यः सबो नमो नमो निघातेभ्यः पञ्चेभ्यः सबो नमो नमः स्वभ्यो मृगयुभ्यः सबो नमो नमः स्वभ्यः स्वपतिभ्यः सबो नमो नमो भवाय चन्द्राय च नमः सदाय च पशुपतये च नमो नीलग्रीवाय च शिबिकण्ठाय च नमः कपतिने च पृथगेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो ईशाय च शिबिविष्टाय च नमो मेढुष्टमाय च घुमते च नमो रस्वाय च वामनाय च नमो हरे च परिधीयसे च नमो